वीरामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पद आगशृण्वन्नोतिभिः श्रीरसादनम् ॐ शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञ अग्निश्च महीन्द्रश्च मे सोमश्च महीन्द्रश्च मे सविता च महीन्द्रश्च मे सरस्वती च महीन्द्रश्च मे पूषा च महीन्द्रश्च मे बृहस्पतिश्च महीन्द्रश्च मे पूर्णमासात्मने सर्जनेभ्याम् नमः चातुर्मास्याय कवचाय आपातालनभस्तराम् भुवन ब्रह्मा रुद्रानुवाकान्त्यवेत् ध्याये दीक्षितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चे कालाक्तपद्दा कलितशिशिखराश्चण्डकोदण्डहस्ताम्भवा मूर्तिभेदाः रुद्राश्रीरुद्रसूक्त प्रकटितविभवाः प्रयच्छन्तु सौख्यम् च भद्रम् च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगतु च मे धामयश्च मे जीवातुश्च मे दीर्घारुद्राय नमस्ते रुद्रमन्यवभूतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यादयिषुः शिवतमा शिवम् बभूवते धनुः शिवाशरम् यातवतयानो रुद्रमृडया याते रुद्रशिवा तदूरघोरा पापकाशी च वो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो इन्द्रश्च मे प्रजापतिश्च महीन्द्रश्च मे आगुंसुश्च मे रश्मिश्च मे राभ्यश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रयणश्च मे वैश्वदेवश्च धनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्य संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनम् वेदान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनम् वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवम् वेद योपामायतनम् वेद आयतनवान् भवति पर्सनल है टीवी नहीं ना हाँ